ॐ नमो भगवते वासुदेवाय। श्रीगुरुचरणकमलेभ्यो नमः। अथ त्रयोदशोऽध्यायः। श्रीशुक उवाच साधु पृष्टं महाभाग त्वया भागवतोत्तम यन्नूतनयशीर्षस्य शृण्वन्नपि कथां मुहुः सतामयं सारभृतां निसर्गो यदर्थवाणी श्रुतिचेतसामपि प्रतिक्षणं न व्यवदच्युतस्य यत् स्त्रियां विटानामिव साधुवार्ता शृणुष्व वहितो राजन्नपि गुह्यं वदामि ते ब्रूयुः स्निग्धस्य शिष्यस्य कुरवो गुह्यमप्युत तथाघवदनान् मृत्यु रक्षित्वा वत्सपालकान् सरित्पुलिनमानीय भगवानिदमब्रवीत् अहोतिरम्यं पुलिनं वयस्या स्वकेल्यसम्पन् मृदुलाच्छवालुकं स्फुटत्सरोगन्धहृतालिपत्रिका ध्वनिप्रतिध्वानलसद्द्रुमाकुलम् अत्र भोक्तव्यमस्माभिर्दिवारूढं क्षुधार्दिता वत्सा समीपे पीत्वा चरन्तु शनकैस्त्रीणम् तथेति पाययित्वार्वा वत्सानारुध्य शाद्वले मुक्त्वा शिक्यानि बुभुजो समं भगवता मुदा कृष्णस्य विश्वकुरुराजिमण्डलै रभ्यानना फुल्लदृशो व्रजार्भका सहोपविष्टा विपिने विरेजुश्छदा यथाम्भोरुहकर्णिकाया केचित् पुष्पैर्दले केचित् पल्लवैरङ्कुरैः फले शग्भिस्त्वग्भिर्दृषद्भिश्च बुभुजो कृतभाजना सर्वे मिथोर्दर्शयन्तः स्वस्वभोज्यरुचिं पृथक् हसन्तो हासयन्तश्चाभ्यवजर्हुसहेश्वरा बिभ्रद्वेणुं जठरपटयुः शृङ्गवेत्रे च कक्षे वामे पाणौ मृषणकबलं तत्फलान्यङ्गुलीषु तिष्ठन् मध्ये स्वपरिसुहृदो हासयन्नर्मभिस्वै स्वर्गे लोके मिषति बुभुजे यज्ञभुग्बालकेली भारतैवं वत्सपेषु भुञ्जानेष्वच्युतात्मसु वत्सास्त्वन्तर्वने दूरं विविशुस्त्रीणलोभिता तां दृष्ट्वा भयसन्त्रस्तान्नूचे कृष्णोऽस्य भीभयम् मित्राण्याशान्मा विरमते हानिशे वत्सकानहम् इत्युक्त्वा त्रितरे कुञ्जगह्वरेष्वात्मवत्सकान् विचिन्वन् भगवान् कृष्णः सपाणिकवलो ययौ अम्भो जन्मजनिस्तदन्तर्गतो मायार्भकस्येषितुर् द्रष्टुं मञ्जुमहित्वं मन्यदपि तद्वत्सानितो वत्सपान् नीत्वान्यत्र कुरुद्वहान्तर्दधात्खेव स्थितो यः पुरा दृष्ट्वा घासुरमोक्षणं प्रभवतः प्राप्तः परं विस्मयम् ततो वत्सान दृष्ट्वेत्य पुलिनेऽपि च वत्सपान् उभावपि वने कृष्णो विचिकाय समन्ततः क्वाप्यदृष्ट्वान्तर्विपिने वत्सान् पालांश्च विश्ववेत् सर्वं विधिकृतं कृष्णः सहसावजगामः ततः कृष्णो मुदं कर्तुं तन्मातॄणां चकस्य च उभयायितमात्मानं चक्रे विश्वकृदेश्वरः यावद्वत्सपवत्सपाल्पकवपुर्यावत्कराङ्घ्र्यादिकम् यावद्यष्टिभिषाणवेणुदलशिग् यावद्विभूषाम्बरम्
यावच्छीलगुणाभिधाकृतिवयो यावद्विहारादिकम् सर्वं विष्णुमयं गिरोऽङ्गवदज सर्वस्वरूपो बभो स्वयमात्मात्मगो वत्सन् प्रतिवार्यात्मवत्सपै क्रीडन्नात्मविहारैश्च सर्वात्मा प्राविशद्व्रजम् तद्वत्सान् पृथङ् नीत्वा तत्तद्गोष्ठे निवेश्य सः तत्तदात्मा भवद्राजस्तत्तत्सद्म प्रविष्टवान् तन्मातरो वेणुरवत्वरोत्थिता उत्थाप्य दोर्भिः परिरभ्य निर्भरम् स्नेहस्नुतस्तन्यपयः सुधासवम् मत्वा परं ब्रह्मसुतानपाययन् ततो नृपोन्मर्दनमज्जलेपना लङ्काररक्षातिलकाशनादिभिः संलालितः स्वचरितैः प्रहर्षयन् सायं गतो यमेन माधवः गावस्ततो गोष्ठमुपेत्य सत्वरम् हुङ्कारघोषैः परिहूतसङ्गतान् स्वकान् वत्सतरानपाययन् मुहुर्लिहन्त्यास्रवदौधसम्पयः गोपीनामात्रितास्मिन् सर्वास्नेहार्धिकां विना पुरोवदास्वपि हरेस्तोकता मायया विना व्रजोकसां स्वतोकेषु स्नेहवल्ल्याब्धमन्वहम् शनैर्निसीमववृधि यथा कृष्णे त्वपूर्ववत् इत्थमात्मात्मनात्मानं वत्सपालमिषेण सह पालयन् वत्सपो वर्षं चिक्रीडे वनगोष्ठयो एकदा चारयन् वत्सान् सरामो वनमाविशत् पञ्चसासूत्र्यामासु हायनापूर्णेष्वजः ततो विदुराचरतो गावो वत्सानुपव्रजम् गोवर्धनादृशिरसि चरन्त्योतदृशुस्तृणम् दृष्ट्वाथ तत्स्नेहवशो स्मृतात्मा स गोव्रजोत्यात्मपदुर्गमार्गः द्विपात्ककुद्ग्रीवौदास्यपुच्छो गाधुङ्कृतैरास्नुपयाजवेन समेत्य गावोधो वत्सान् वत्सवत्योऽप्यपाययन् गिलन्त्यैव चाङ्गानि लिहन्त्यस्वौधसम्पयः गोप्यास्तद्रोधनायास मध्यलज्जोरुमन्युना दुर्गाध्वकृच्छ्रतृभ्येत्य गोवत्सैर्ददृशुः सुतान् तदीक्षणोत्प्रेमरसाप्लुताशया जातानुरागागतमन्यपूर्वकान् उदुह्य दोर्भे परिरभ्य मूर्धनि घ्राणैरवापुः परमामुदं ते ततः प्रवयसो गोपास्तोकाश्लेषसु निर्वृता कृच्छ्राच्छनैरपगतास्तदनुस्मृत्युदश्रवः व्रजस्य रामः प्रेमर्धेर्वीक्षोत्कण्ठ्यमनुक्षणं मुक्तस्तनेष्वपत्येष्वप्यहेतुविदचिन्तयत् किमेतदद्भुतमिव वासुदेवेऽखिलात्मनि व्रजस्य सात्मनस्तोकेष्वपूर्वं प्रेम वर्धते केयं वा कुत आयाता दैवी वा नार्युतासुरी प्रायो मायास्तु मे भर्तुर्नान्या मेऽपि विमोहिनी इति संचिन्त्य दाशार्हो वत्सान् सवयसानपि सर्वानाच्चष्टवैकुण्ठं चक्षुषा वयुनेन सह सुरेशा ऋषयो न चैते त्वमेव भाषे सभिदाश्रयेऽपि सर्वं पृथक्त्वं निगमात् कथं वदेत्युक्तेन वृत्तं प्रभुणा बलो वै तावदेत्यात्मभूरात्म मानेन त्रुट्यनेहसा पुरोवदब्दं क्रीडन्तं
ददृशे सकलं हरिं। यावन्तो गोकुले बाला सवत्सा सर्व एव हि मायाशये शयानामे नाद्यापि पुनरुत्थिता। इत एतेऽत्र कुत्रत्या मन्माया मोहितेतरे तावन्त एव तत्राब्धं क्रीडन्तो विष्णुना समम्। एवमेतेषु भेदेषु चिरं ध्यात्वा स आत्मभू सत्याके कतरे नेति ज्ञातुं नेष्टे कथञ्चन। एवं सम्मोहयन् विष्णुं विमोहं विश्वमोहनं स्वयैव मायया जोपे स्वयमेव विमोहितः। तं यां तमोवह्निहारं खद्योतार्चिरिवाहनि महते तरमायेष्यं निहन्त्यात्मनि युञ्जतः। तावत् सर्वे वत्सपाला पश्यतो जस्य तत्क्षणात् व्यदृश्यन्तः घनश्यामा पीतकौशेयवाससः। चतुर्भुजा शङ्खचक्र गदा राजीव पाणयः किरीटिनः कुण्डलिनो हारिणो वनमालिनः। श्रीवत्साङ्गदोरत्न कम्बुकङ्कणपाणयः नूपुरैकटकैर्भाता कटिसूत्राङ्गुलीयकैः अङ्घ्रिमस्तकमापूर्णस्तुलसी नवदामभिः कोमले सर्वगात्रेषु भूरिपुण्यवदर्पितैः चन्द्रिका विशदस्मेरै सारुणापाङ्गवीक्षितैः स्वकार्थानामिव रजः सत्त्वाभ्यां सृष्टपालकः आत्मादिस्तम्भपर्यन्तैर्मूर्तिमद्भिश्चराचरैः नृत्यगीताद्यनेकार्हैः पृथक् पृथगुपासिता। अणिमाद्यैर्महिमभिः रजाद्याभिर्विभूतिभिः चतुर्विंशतिभिस्तत्त्वैः परेता महदादिभिः कालस्वभावसंस्कार कामकर्मगुणादिभिः स्वमहिध्वस्तमहिभिर्मूर्तिमद्भिरुपासिता। सत्यज्ञानानन्तानन्द मात्रेकरसमूर्तयः अस्पृष्टभूरिमाहात्म्या अपि ह्युपनिषदृशाम्। एवं सकृद्ददर्शाजः परब्रह्मात्मनोऽखिलान् यस्य भासा सर्वमिदं विभाति सचराचरम्। ततोऽतिकुतुकोद्वृत्तस्तिमितैकादशेन्द्रियः तद्धाम्ना भूद्दजस्तूष्णीं पूर्देव्यन्तीव पुत्रिका। इति रेषे तर्के निजमहिमनि स्वप्रमितिके परत्राजातो तन्निरसन्मुख ब्रह्मकमितौ। अनीशेऽपि द्रष्टुं किमिदमिति वा मुह्यति सति चच्छादाजो ज्ञात्वा सपदि परमो जाजवनिकाम्। ततोर्वाक्प्रतिलब्धाक्ष कः परे तव दुःखितः कृच्छ्रादुन्मील्य वै दृष्टे राचष्टेदं सहात्मना सपद्येवाभितः पश्यन् दिवो पश्यत् पुरः स्थितं वृन्दावनं जनाजीव्य द्रुमाकीर्णं समाप्रियं यत्र नैसर्गदुर्वैरा सहासन् नृमृगादय मित्राणि वाजितावास द्रुतरुत्तर्षकादिकं तत्रोद्वहत् पशुपवंशशिशुत्वनाट्यं ब्रह्मद्वयं परमनन्तमगाधबोधं वत्सान् सखीनिव पुरा परितो विचिन्वा
देकं सपाणिकबलं परमेष्ठ्य चष्ट दृष्ट्वा त्वरेण निजधोरणतोऽवतीर्य पृथिव्यां वपुकनकदण्डमिवाभिपात्य स्पृष्ट्वा चतुर्मुकुटकोटिभिरङ्घ्रियुग्मं नत्वा मुदश्रुसुजलैरकृताभिषेकम् उत्थायोत्थाय कृष्णस्य चिरस्य पदयो पतन् आस्ते महित्वं प्राग्दृष्टं स्मृत्वा स्मृत्वा पुनः पुनः शनैरथोत्थाय विमृज्य लोचने मुकुन्दमुद्वीक्ष्य विनम्रकन्धर कृताञ्जलिप्रश्रयवान् समाहिता सवे पथुर्गद्गदयैलतेलया। ओम नमो भगवते वासुदेवाय। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे त्रयोदशोपारायणः। भगवते श्रीकृष्णार्पणमस्तु।